नमस्ते। महाराष्ट्र न्यूज़ मध्ये सर्वेषां स्वागतम्। साप्ताहिक वार्ताः श्रूयन्तां। प्रवाचकः निखिल बडवे। मुख्यवार्ता। संसद उभयोः सदनयोः राष्ट्रपते द्रौपदी मुर्मू महोदयाः अभिभाषणानन्तरं धन्यवादः प्रस्तावे चर्चा अभवत्। राहुल गांधी स्वकीये वक्तव्ये अग्निवीरः भाष्यासु दिनक्रममपि उच्चापितवान्। उभाभ्यां सदनाभ्यां भारतीय क्रिकेट दल द्वारा 20-20 पुरुषविश्वचषकस्पर्धायाः जय प्राप्तवान् भारतीय दलाय वर्धापनदिनानि अभिनन्दनानि कृतवान्। प्रधानमंत्री नरेंद्र मोदी रूस अन्तर्राष्ट्रीयदेशयोः चिकित्सा तथा च अक्षरारिक मानांकायाः प्रथमचरणे नगरे प्राप्तवान्। झारखंड विधानसभायां हेमंत सोरेन सर्वकारेण निष्पत्तया अधिष्ठवान्। मुम्बय्या विविधेषु भागेषु अत्याधुनिकवृष्ट्याः कारणेन सामान्यं जनजीवनं प्रभावितं जातम्। शीर्षः न्यायालयः नीट परीक्षा संपादानां नैकासां याचिकानां वादभ्रमणं कुर्वन् अस्ति। इदानीं सोलापुर जनपदस्य वार्ताः। मुख्यमंत्री लाडली भगिनी योजना कृते सेतु कार्यालये तथा च संबंधित कार्यालये बहुत्र महिलानां संदर्भः अस्ति। आषाढ़ी एकादश्याः निमित्तं सर्वे प्रान्ततः 1150 रेलयानानि तथा च 5,000 बसयानानि निश्चितम्। जुळे सोलापुर स्थित मेहता प्राथमिक प्रशालायाः मध्ये 10वी कक्षायाः छात्राणां कृते मार्गदर्शनम् अभवत्। मार्गदर्शकः आसीत् तत्र काशीनाथ भातगुणुंकी महोदयः। सोलापुर शहरे तथा जनपदे वैद्यकीयः सम्पन्नः। 11 तथा 12 कक्षायाः कृते महाविद्यालये तत्र बायोमेट्रिक उपस्थितिः अनिवार्या कृताः इति आदेशः आदिष्टवान्। कक्षा 5 तथा 8 कृते शिष्यवृत्तिपरीक्षाः फलम् आगतम्। सोलापुर शहरस्य तथा जनपदस्य परिणामः प्रशालायाः उत्तमः अस्ति। जनपदतः 30% छात्राणां कृते प्राप्तः पुरस्कारः प्राप्तवान्। काशीपीठस्य प्रबोध प्रवीण पंडित परीक्षायाः परिणामः आगतः। प्रभाते 9 शाला प्रथमकक्षायाः कृते समस्या भविष्यति। सोलापुर शहरस्य 49 शालायाः उक्तवन्तौ इति प्राथमिक शिक्षण प्रशासन अधिकारी उक्तवान्। भारतीय क्रिकेट दल गत सप्ताहे स्वदेशे आगतवान्। प्रथमं देहल्यां पंतप्रधान मोदी महोदयैः स्वागतं कृतवन्तौ। अनन्तरं मुम्बय्या मध्ये बहु उत्साहेन स्वागतम् अभवत्। बुधवासरे तथा गुरुवासरे दिनद्वये गजानन महाराजस्य पालखी सोलापुरे आगमिष्यति। बुधवासरे कुचन प्रशालायाः निवासः तथा गुरुवासरे उपलब्ध कार्यालये निवासः अस्ति। शुक्रवासरे पंढरपुरे प्रस्थानं करिष्यति। महिला क्रिकेट दलः भारतीय संघ विजयं प्राप्तवान्। इदानीं शनिवासरे हरिभाई देवकरण प्रशालायाः मध्ये आषाढ़ी एकादश्या निमित्तं पालखी दिंडी समारंभः भविष्यन्ति। 5वी कक्षायाः छात्राः सहभागं गृह्णन्ति। अन्ते तापमानः कमाल 32°C किमान 21°C इति वार्ताः। अग्रिमसप्ताहे पुनर्मिलामः। धन्यवादः।